ॐ रूपं महते बहुवक्त्रनेत्रं महाबाहु बहुबाहुरुपादं बहुदरं बहुद्रष्टा कराळं दृष्ट्वा लोकान् प्रविततास्तथाहम्। ॐ नभः स्पृशं दीप्तमनेकवर्णं व्यक्ताननं दीप्तविशालनेत्रं दृष्ट्वा हितं प्रविततान्तरात्मा धृतिं न विदामि समं च विष्णुं। ॐ दृष्ट्वा कराळानि च ते मुखानि दृष्टैव काळानलसन्निभानि दिशो न जाने न लभे च शर्म प्रसीद देवेश जगन्निवास। ॐ च त्वं धृतराष्ट्रस्य पुत्रः सर्वे हि वावनिपालसङ्घे भीष्मो द्रोणः सूतपुत्रस्तथासु सहास्मदीयैरपि जोधमुक्षे। ॐ वक्त्राणि ते त्वरमाणा विशन्ति द्रष्ट्रा कराळानि भयानकानि केचित् विलग्ना दशनान्तरेषु सदृशन्ते चूर्णितहितुत्तमानि। यथा नवीना बहवम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीरा पतङ्गा विशन्ति नाशाय समृद्धवेगाः तथैव नाशा।